इन्द्रद्युम्नः पाण्ड्यखण्डादिराजः त्वद्भक्तात्मा चन्द्रनाद्रौ कदाचित् त्वत्सेवायामग्नधीरानुलोके नैवागस्त्यम् प्राप्तमातिथ्यकामम् कुम्भोद्भूतिः संवृतक्रोधभारः स्तब्धात्मत्वम् हस्तिभूयम् भजेति शब्द्वादैनम् प्रत्यगात्सोऽपि देवे हस्तीन्द्रत्वम् त्वस्मृति व्यक्तिधन्यम् दुग्धाम्भोदेः मध्यभाजित्रिकूटे क्रीडन् शैले योतपोऽयम् वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानाम् कुत्र नोत्कर्षलाभः स्वेन स्तेम्ना दिव्यदेशत्वशक्त्या सोऽयम् केदानप्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्याम् यूथैः सार्धम् त्वत्प्रणन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जयग्राहैनम् हस्तिनम् पाददेशे शान्त्यक्तम् हि शान्तिदोषि स्मकानम् त्वत्सेवाया वैभवात् दुर्निरोधम् युध्यन्तम् तम् वत्सराणाम् सहस्रम् प्राप्ते काले त्वस्य दैकाग्रसिद्ध्ये नक्राक्रान्तम् हस्तिवर्यम् व्यदास्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोच्चित्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तम् निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठम् सोऽन्वगादीत्परात्मन् श्रुत्वा स्तोत्रम् निर्गुणस्त्वम् समस्तम् ब्रह्मेशादेनाहमित्यप्रयाते सर्वात्मा त्वम् भूरि कारुण्यवेगान् साक्षारूढप्रेक्षितो भूपुरस्तात् हस्तीन्द्रन्तम् हस्तपद्मेन धृत्वा चक्रेण त्वम् नक्रवर्यम् प्रदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यम् प्राप्य देदीप्यते स्म एतद्वृत्तम् त्वाम् च माम् च प्रगेयो गाये सोऽयम् भूयसे श्रेयसे स्यात् इत्युक्त्वेनम् तेन सार्धम् गतस्वम् दिष्णम् विष्णो पाहि वातालयेश। इन्द्रद्युम्नः पाण्ड्य